भवन्ति मानो मर्यादीनिकतायुर्गन्तो अधिकचोरविजयन्तर्षमदितिर्माता सपिता सपुत्रा स्वे देवा यो हो शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः गणपतिं हवामहे प्रियाणान्वा प्रियपतिं हवामहे निधीनान्वा निधिपतिं हवामहे पशो मम आहम जानि गर्वधम।